महाभारतम् अज्ञातवासारम्भः। अयि सहोदराः, इतः परं वर्षं यावत् अस्माभिः अज्ञातवासः आचरणीयः अस्ति। अज्ञातवासकाले कोऽपि अस्मान् यथा न अभिजानीयात् तथा जागरूकतया आश्रयणीया अस्माभिः। अज्ञातवासकालं कस्मिन् देशे यापयाम वयम् इति पृष्टवान् धर्मराजः। पाञ्चालः, चेदिः, मत्स्यः, शूरसेनः, नवराष्ट्रं, मल्लः, साल्वः, युगन्धरः, कुन्तिः, सुराष्ट्रम्, अवन्ती इत्येते देशाः सुसमृद्धाः सन्ति। अतः तेषु कस्मिंश्चित् वयम् अज्ञातवासाचरणं कर्तुं शक्नुयाम। धर्मदेवतायाः अनुग्रहस्य कारणतः अज्ञातवासकाले कोऽपि विघ्नः न आपतिष्यति इति भावयामि अहम् इति उक्तवान् अर्जुनः। मत्स्यदेशस्य राजा विराटः धर्मशीलः पराक्रमी च इति श्रूयते। सः अस्मद्धितकाङ्क्षी चापि। अतः वयं वर्षं यावत् तस्य सेवां करवाम। भवत्सु कः कां वृत्तिं कर्तुं शक्नोति इति पृष्टवान् धर्मराजः। तदा अर्जुनः खेदमिश्रितस्वरेण, अग्रज, वयं तु यया कयाचित् वा वृत्त्या जीवितुं शक्नुयाम, किन्तु येन कदापि अन्यस्य सेवा एव न कृता तादृशः भवान् कथं वा विराटराजस्य सेवां कुर्यात् इत्येव चिन्ता अस्माकम्। भवतः भाविनीं दशां स्मरन्तः नितरां खेदम् अनुभवामः वयम् इति उक्तवान्। अहं ब्राह्मणवेषं धृत्वा कङ्कनाम्ना विराटस्य सभां प्रवेक्ष्यामि। अक्षक्रीडया विराटं तत्सामन्तराजान् च तोषयिष्यामि। इतः पूर्वं भवान् किं करोति स्म इति यदा ते पृच्छेयुः तर्हि धर्मराजस्य आत्मीयः आसम् इति वदिष्यामि इति उक्त्वा धर्मराजः भीमं दृष्ट्वा, भीमसेन, विराटस्य आस्थाने किं वा करिष्यति भवान् इति पृष्टवान्। पाककरणे मम सामर्थ्यम् अस्ति, अतः वललनाम्ना अहं तस्य आस्थानं प्रवेक्ष्यामि। अपूर्वैः पाकैः विराटं सन्तोषयिष्यामि च। आयुधं विनैव काष्ठानि विदार्य महान्तं काष्ठराशिम् अपि लीलया आनेष्यामि। साहसकार्यार्थम् अपि राजा माम् एव यथा आह्वयेत् तथा करिष्यामि। राज्ञः मनोरञ्जनार्थं श्रेष्ठम् अपि मल्लं जेष्यामि। यदि कोऽपि पृच्छेत् तर्हि अहं पूर्वं धर्मराजस्य पाचकः आसम् इति वदिष्यामि। कोऽपि माम् अभिज्ञातुं यथा न शक्नुयात् तथा जागरूकतया व्यवहरिष्यामि। मद्विषये कापि चिन्ता करणीया नास्ति भवद्भिः इति उक्तवान् भीमः। अर्जुनस्य तु समस्या न आसीत्। नपुंसकः भवतु भवान् इति पूर्वम् ऊर्वशी यदा शापं दत्तवती आसीत् तदा एव इन्द्रः उक्तवान् आसीत् यत् अज्ञातवासकाले वर्षं यावत् भवान् नपुंसकत्वम् अनुभवतु इति। अहं बृहन्नलानाम्ना विराटस्य आस्थानं प्रवेक्ष्यामि। हस्तस्थाः किणादयः यथा न दृश्येरन् तथा कङ्कणानि धरिष्यामि। नपुंसकवेषेण गत्वा विराटस्य अन्तःपुरस्त्रीः तोषयिष्यामि। पूर्वं भवान् किं करोति स्म इति यदि कोऽपि पृच्छेत् तर्हि अहं द्रौपद्याः सेवां करोमि स्म इति वदिष्यामि इति उक्तवान् अर्जुनः। अहं दामग्रन्थिनाम्ना विराटस्य आस्थानं प्रविश्य अश्वानां पर्यवेक्षकः भविष्यामि। अश्वानां चिकित्साम् अपि करिष्यामि। अश्वचिकित्सा तु मया सम्यक् ज्ञायते एव। पूर्वम् अहं धर्मराजस्य आस्थाने अश्वाधिकारी आसम् इति वदिष्यामि इति उक्तवान् नकुलः। तन्त्रपालनाम्ना विराटस्य आस्थानं प्रविश्य अहं विराटस्य गवां सेवां करिष्यामि।
एतादृशं कार्यं मया पूर्वं कृतम् आसीत् एव। पशुचिकित्सा अपि मया ज्ञातपूर्वा एव इति उक्तवान् सहदेवः। द्रौपदीविषये किं करणीयम् इति न ज्ञातं धर्मराजेन। सा सर्वदा एव अन्यसेवां प्राप्तवती आसीत्, न तु कस्यापि सेवां कृतवती आसीत्। कोमलकाया सा सदा पतिसन्निधौ एव भवति स्म। धर्मराजस्य चिन्ताम् अवगतवती द्रौपदी मद्विषये चिन्ता किमर्थम्? सैरन्ध्रीकार्यं करिष्यामि अहम्। सैरन्ध्री सेविका इव न दृश्यते। अहं स्त्रीणां केशप्रसाधनेन अलङ्करणेन च राजपरिवारस्य महिलाः तोषयन्ते सुदेष्णायाः आधीन्ये रहसि स्थास्यामि इति उक्तवती। अनुजैः द्रौपद्या च श्रावितं निर्णयं श्रुत्वा धर्मराजः नितरां सन्तुष्टः। भवन्तः द्रुपदसमीपं गच्छन्तु इति धौम्यं सूतम् अन्यान् च सूचितवान् सः। रिक्तं रथम् आरुह्य भवन्तः द्वारकां गच्छन्तु इति इन्द्रसेनप्रभृतीन् मन्त्रिणः उक्तवान्। पाण्डवाः कुत्र गताः इति वयं न जानीमः इति सर्वत्र वदन्तु इति तान् सर्वान् सूचितवान्। राजसेवासमये कथं व्यवहरणीयम् इत्यादिकं पाण्डवान् बोधितवान् धौम्यः। सर्वेषां निर्गमनस्य अनन्तरं पाण्डवाः आयुधानि गृहीत्वा द्वैतवनात् प्रस्थितवन्तः। नदीः पर्वतान् च अतिक्रम्य गच्छन्तः ते मत्स्यदेशं प्राप्तवन्तः। मत्स्यदेशः दशार्णात् उत्तरतः, पाञ्चालात् दक्षिणतः, शूरसेनदेशयोः मध्ये च आसीत्। मत्स्यदेशे पदं स्थापितवती द्रौपदी महतीं श्रान्तिम् अनुभवन्ती। अत्र मार्गाः सम्यक् नासन्ति। समीपे कृषिभूम्यादयः न दृश्यन्ते। एतस्मात् भासते यत् विराटनगरम् इतः सुदूरे स्यात् इति। अहं नितरां श्रान्ता अस्मि। अग्रे गमनं सर्वथा असाध्यम्। अतः अद्य रात्रौ अत्रैव वासं कृत्वा श्वः गमनम् अनुवर्तयाम इति उक्तवती। तस्मिन् एव दिने अरण्यस्य अतिक्रमणम् इच्छन् धर्मराजः अर्जुनं सूचितवान् यत् भवान् द्रौपदीम् उन्नयतु इति। अर्जुनः तथैव कृतवान्। ततः अग्रे गताः ते विराटनगरसीमां प्राप्तवन्तः। इदानीम् आयुधविषये किं करणीयम् इति चिन्ता प्राप्ता धर्मराजेन। आयुधैः सह नगरप्रवेशः न युक्तः। तत्रापि अर्जुनस्य गाण्डीवं तु सर्वैः ज्ञायते एव। अस्माकम् अभिज्ञानार्थं तत् उपकुर्यात् अपि इति चिन्तयित्वा धर्मराजः अर्जुनं सूचितवान् यत् आयुधानां गोपनार्थं योग्यं स्थलम् अन्विष्यतु इति। अर्जुनः परितः सुसूक्ष्मं दृष्टवान्। तत्र सः श्मशानभूमिं, विशालम् उन्नतं शमीवृक्षं च दृष्टवान्। अत्र कोऽपि न आगच्छन्ति प्रायः। आगच्छेत् चेदपि शमीवृक्षस्य शिखरभागं न परिलक्ष्यते। अतः शमीवृक्षस्य शाखानां मध्ये आयुधानां स्थापनं वरं भवेत् इति निश्चितवान् अर्जुनः। सर्वे आयुधानि स्कन्धात् अवतार्य भूमौ स्थापितवन्तः। तानि सम्यक् बद्धानि। धर्मराजस्य आज्ञायाः अनुगुणं नकुलः शमीवृक्षम् आरुह्य यत्र जलबिन्दुः अपि न पतेत् तत्र पर्णसमूहस्य मध्ये आयुधानि स्थापयित्वा तदुपरि एकं शवम् अपि स्थापितवान्। शवस्य उन्नयनसमये कोऽपि गोपालकः दूरात् दृष्टवान् एव। तदा पाण्डवाः तम् उद्दिश्य शताधिकवर्षीया अस्माकं पितामही दिवङ्गता अस्ति। कुलाचारानुगुणं तस्याः शवः शमीवृक्षस्य उपरि स्थापितः इति उक्तवन्तः। अनन्तरं ते विराटनगरं प्रति प्रस्थितवन्तः। परस्पराभिज्ञानार्थं ते जयः, जयन्तः, विजयः, जयत्सेनः, जयद्वलः इत्येतानि गुप्तनामानि अपि निश्चितवन्तः।
विराटनगरगमनमार्गे धर्मराजः दुर्गादेवीं ध्यात्वा अम्ब भवती एव शरणम् अस्माकं, कृपया अस्मान् रक्षतु इति प्रार्थितवती। तदा दुर्गा दिव्यरूपं धृत्वा प्रत्यक्षीभूय अचिरात् एव प्रवर्तिष्यमाणे युद्धे जयं प्राप्य भवान् सुखं प्राप्स्यति इति उक्त्वा आशीर्वादेन अनुगृह्य अन्तर्हिता अभवत्। अनन्तरं धर्मराजः नद्यां स्नात्वा नमस्कारस्थितौ तिष्ठन् धर्मदेवतां ध्यात्वा यक्षरूपेण आगत्य भवता यस्य वरस्य दानं प्रतिज्ञातम् आसीत् तं वरम् अहम् इदानीं प्राप्तुम् इच्छामि इति प्रार्थितवान्। अनन्तरक्षणे एव कमण्डलुद्धारिणः काषायवस्त्रधारिणः यतेः रूपं प्राप्तं तेन अन्येषाम् अपि वेषपरिवर्तनार्थम् अपेक्षितानि साधनानि तत्र प्रत्यक्षीभूतानि। ततः सर्वे पाण्डवाः स्वस्य अपेक्षायाः अनुगुणं साधनानि चित्वा यथोचितं वेषपरिवर्तनं कृतवन्तः। धर्मराजः अक्षसाधनानि उत्तरीयेण बद्ध्वा विराटस्य आस्थानम् आगतवान्। सन्न्यासिवेषेण स्थितस्य तस्य मुखस्य कान्तिं दृष्ट्वा विराटः नितराम् आश्चर्यचकितः। यदि एतस्य पृष्ठतः परिवारः कोऽपि स्यात् तर्हि एषः चक्रवर्ती इव एव भासते इति भावनां प्राप्तवान् विराटः। धर्मराजः विराटसमीपम् आगत्य राजन्, सर्वस्वस्य नाशनात् खिन्नः अहं कानिचन दिनानि भवतः आस्थाने स्थातुम् इच्छन् अत्र आगतः अस्मि। व्याघ्रपादगोत्रं मम, कङ्कः इति मम नाम। पूर्वम् अहं धर्मराजस्य आप्तः आसम्। द्यूते अहम् एव यदि पराजयं प्राप्नुयाम् तर्हि अपि धर्मराजः मत्तः किमपि न स्वीकरोति स्म। भवता अपि मद्विषये तथैव व्यवहरणीयम् इति मम अपेक्षा इति उक्तवान्। एतत् श्रुत्वा विराटः, भवतः अत्र स्थितिः मम सन्तोषाय एव। भवतः असन्तोषः यथा स्यात् तथा मम परिवारस्य सदस्यः कोऽपि यदा व्यवहरेत् तर्हि तम् अहं दण्डयेयम्। कस्मैचित् अपि धनधान्यादिकं भवता दातव्यं भवति चेत् भवान् निस्सङ्कोचं मां सूचयतु, अहं दास्यामि। सर्वे माम् इव भवन्तम् अपि आदरेण द्रक्ष्यन्ति इत्यत्राह इति उक्तवान्। ततः अल्पे एव काले श्वेतवस्त्रधारी भीमः राज्ञः समीपम् आगतवान्। तस्य एकस्मिन् हस्ते दर्वी अपरस्मिन् छुरिका च आसीत्। सः विराटं नमस्कृत्य मम नाम वललः इति विविधान् रुचिकरान् पाकान् सज्जीकर्तुं समर्थः अस्मि अहम् इति उक्तवान्। प्रथमदर्शनात् एव भासते खलु भवान् पाचकः न स्यात् इति उक्तवान् विराटः। मम पाकस्य वैशिष्ट्यं धर्मराजः सम्यक् जानाति। शक्त्या अपि अहम् अद्वितीयः अस्मि। गजैः सह सिंहेन सह वा लीलया युद्धं कर्तुं शक्नोमि अहम् इति उक्तवान् भीमः। भवतु नाम, मम पाकशालायां पाचकप्रमुखः सन् भवान् कार्यं करोतु इति उक्त्वा विराटः भीमं पाकशालां प्रति प्रेषितवान्। अत्रान्तरे द्रौपदी मलिनवस्त्राणि धृत्वा विकीर्णकेशा सती सैरन्ध्रीवेषेण मार्गे सञ्चारम् आरब्धवती। तां दृष्ट्वा नगरवासिनः पृष्टवन्तः, अम्बा का भवती, किं करोति भवती इति। तदा द्रौपदी उक्तवती, अहं सैरन्ध्री, यः मां पोषयति तस्य यथोचितसेवा मम वृत्तिः इति। प्रासादस्य अट्टे स्थित्वा सुदेष्णा द्रौपदीं दूरात् एव दृष्ट्वा सेविकाद्वारा स्वसमीपम् आनाय्य का भवती, किं कार्यं करोति भवती इति पृष्टवती। देवी, अहं सैरन्ध्री, केशप्रसाधनं, सुगन्धद्रव्यलेपनं, पुष्पालङ्कारः, मालारचनम् इत्यादिषु अहं निष्णाता। कृष्णस्य पत्नी सत्यभामा
पाण्डवानां पत्नी द्रौपदी च मम कार्यं दृष्ट्वा पूर्वं बहुवारं श्लाघितवत्यौ। द्रौपदी तु मां प्रेम्णा मालिनी इति सम्बोधयति स्म इति उक्तवती द्रौपदी। भवत्याः रूपं तावत् आकृष्टम् अस्ति यत् दर्शनमात्रेण कोऽपि पुरुषः सम्मोहितः भवेत्। भवतीं यदि महाराजः पश्येत् तर्हि सः मम मुखम् अपि द्रष्टुं न इच्छेत्। अतः मम अन्तःपुरे भवत्यै आश्रयदानार्थम् अहं बिभेमि इति उक्तवती सुदेष्णा। महाराज्ञी, मत्कारणतः कस्यापि चित्तं विकलं न भविष्यति। कोऽपि मां कलुषीकर्तुम् अपि न शक्नोति। पञ्चगन्धर्वाः मम पतयः ते प्रतिक्षणं मां पश्यन्तः भवन्ति। अन्यस्य पादक्षालेन पूर्वदिनान्नखादेन च यदि भवती मां न प्रवर्तयेत् तर्हि अहं सन्तोषेण भवत्याः सेवां कुर्याम्। अहं सामान्यस्त्रीवत् एव भवत्या द्रष्टव्या। यदि कोऽपि मां पीडयेत् तर्हि मम पतिषु अन्यतमः कश्चित् तं रात्रिसमाप्त्यभ्यन्तरे मृत्युलोकादिथिं कुर्यात् इति उक्तवती द्रौपदी। सुदेष्णा द्रौपद्यै आश्रयदानम् अङ्गीकृतवती। अनन्तरं नपुंसकवेषेण अर्जुनः विराटसभां प्रविष्टवान्। रक्तवस्त्रधारी सः राजसमीपम् आगत्य, महाराज, मम नाम बृहन्नला इति। नाट्यकलायां मत्समाना अन्या व्यक्तिः नास्ति लोके। वेणीरचनं, मालाग्रन्थनम् इत्यादिषु अपि अहं निपुणा अस्मि इति उक्तवान्। विराटः तद्वचने अविश्वासं प्रकटयन्, भवदङ्गसौष्ठवं तावत् धनुर्विद्यानिपुणस्य इव एव अस्ति खलु इति उक्तवान्। अहं तु धनुषः सामान्योपयोगम् अपि न जानामि। एवं स्थिते नैपुण्यस्य का कथा? सङ्गीते मम श्रमः, वीणा मृदङ्गादिवादेन नृत्ये चापि अहं निपुणा अस्मि इति उक्तवान् अर्जुनः। ततः विराटः पुत्रीम् उत्तराम् आहूय, वत्से, एषा बृहन्नला, इतः परं भवती एतस्याः सकाशात् नृत्यादिकम् अभ्यस्यतु इति उक्तवान्। अर्जुनः उत्तरया सह अन्तःपुरं प्रति गतवान्। ततः अल्पे एव काले विराटः यदा अश्वशालां गतवान् तदा नकुलः अश्वान् परीक्ष्यादृष्ट्या निर्निमेषं पश्यन् तत्र स्थितः आसीत्। विराटः भटम् उद्दिश्य, एषः तरुणः अश्वविद्यानिपुणः इव भाति, एतं सभाम् आनयतु इति आदिश्य ततः गतवान्। राजसभां गतः नकुलः विराटम् उद्दिश्य, महाराज, जीविकाप्राप्त्युद्देशेन अहं भवतः देशम् आगतवान् अस्मि। यदि अहम् अश्वानां पर्यवेक्षणे नियोजितः स्याम् तर्हि अश्वानां प्रशिक्षणे, चिकित्सायां च साहाय्यं कुर्याम्। पूर्वम् अहं धर्मराजस्य अश्वशालायां प्रमुखः आसम्। मम नाम दामग्रन्थिः इति उक्तवान्। विराटः तस्य निवेदनं पुरस्कुर्वन् तम् अश्वशालायाः रथव्यवस्थायाः च प्रमुखं कृतवान्। ततः अल्पे एव काले सः देवः विराटस्य आस्थानं प्रविष्टवान्। सः गोपालकस्य वेषं धृत्वा, पुष्पहारं चापि धृत्वा, रज्जुं दीर्घदण्डं च हस्तेन गृहीतवान् आसीत्। सः राजसमीपम् आगत्य, महाराज, अहम् अरिष्टनेमिः नाम कश्चन वैश्यः। धर्मराजस्य सहस्रशः गावः मदधीनाः आसन्। गोपालने अहं निपुणः। मां तन्त्रपालनाम्ना अपि निर्दिशन्ति जनाः इति उक्तवान्। विराटः सन्तोषेण तं गोपालकगणस्य प्रमुखं कृतवान्। एवं पञ्च अपि पाण्डवाः, द्रौपदी च, विराटस्य आस्थानं प्रविश्य अज्ञातवासम् आरब्धवन्तः। अनुवर्तते।